ॐ श्रीगुरुभ्यो नमः। ॐ श्रीगुरुभ्यो नमः। ॐ श्रीकृष्णाय परमात्मने नमः। श्रीमद्भगवद्गीता अथ तृतीयोऽध्यायः कर्मयोगः। Very good. Now we are practicing chapter 3, 18th verse. Okay, 18th verse. Just repeat 3 times after me. Naiva tasya, नैव तस्य नैव तस्य नैव तस्य कृतेनार्थः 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 नैव तस्य कृतेनार्थः नैव तस्य कृतरार्थः कृतेनार्थः कृतेनार्थः नैव तस्य कृतेनार्थः नैव तस्य कृतेनार्थः नैव तस्य कृतेनार्थः Very good. ना कृतेनेह न कृतेनेह न कृतेनेह न कृतेनेह कश्चन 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 ना कृतेनेह कश्चन न कृतेनेह कश्चन न कृतेनेह कश्चन न कृतेनेह कश्चन नैव तस्य कृतेनार्थः ना कृतेनेह कश्चन नैव तस्य कृतेनार्थः न कृतेनेह कश्चन नैव तस्य कृतेनार्थः न कृतेनेह कश्चन नैव तस्य कृतेनार्थः न कृतेनेह कश्चन One more 2 times. नैव नैव तस्य कृतेनार्थः ना कृतेनेह कश्चन नैव तस्य कृतेनार्थः न कृतेनेह कश्चन नैव तस्य कृतेनार्थः न कृतेनेह कश्चन Very good. न चास्य न चास्य न चास्य न चास्य न चास्य सर्वभूत न चास्य सर्वभूतेषु न चास्य सर्वभूतेषु न चास्य सर्वभूतेषु न चास्य सर्वभूतेषु कश्चिदर्थ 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 व्यपाश्रयः न- कश्चिदर्थः व्यपाश्रय न कश्चिदर्थ कश्चिदर्थ व्यपाश्रयः कश्चिदर्थ व्यपाश्रयः कश्चिदर्थः व्यपाश्रयः न कश्चिदर्थः व्यपाश्रयः न na कश्चिदर्थः is not there कश्चिदर्थव्य पाश्रयः न na is not there na is not there sorry कश्चिदर्थ कश्चिदर्थ व्यपाश्रयः कश्चिदर्थ व्यपाश्रयः sorry कश्चिदर्थः व्यपाश्रयः न okay na is कश्चिदर्थः not there na is not there कश्चिदर्थः व्यपाश्रयः कश्चिदर्थः व्यपाश्रयः न कश्चिदर्थः व्यपाश्रयः कश्चिदर्थ व्यपाश्रयः कश्चिदर्थः व्यपाश्रयः कश्चिदर्थ व्यपाश्रय कश्चिदर्थव्यपाश्रयः
कश्चिदर्थः व्यपाश्रयः That tha, that ha sound is heard here. There is no ha. Okay. Kaschi dartha darthavyapa. Immediately you have to go to vya. Kaschi dartha vyapashrayah. Kaschi dartha Kashchidarthavyapashrayah. कश्चिदर्थः व्यपाश्रयः See, that Kashchidartha is not there. I'm giving that little bit of pause because so that you can pronounce, but there is no ha sound there, no half ha also. Kashchidartha, Kashchidarthavya, you can say. Kashchidarthavya pashrayah. That also you can. Kashchidarthavya. If you say that, that ha sound will not. Okay, कश्चिदर्थव्यपाश्रयः very good. कश्चिदर्थव्यपाश्रयः कश्चिदर्थव्यपाश्रयः Very good. न चास्य सर्वभूतेषु न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः कश्चिदर्थव्यपाश्रयः न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः 3 times. न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः नैव तस्य कृतेनार्थः न कृतेनेह कश्चनः न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः नैव तस्य कृतेनार्थः न कृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः. One more time I recite slowly, then you recite 3 times. नैव तस्य कृतेनार्थः न कृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः. नैव तस्य कृतेनार्थः न कृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः नैव तस्य कृतेनार्थः न कृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः नैव तस्य कृतेनार्थः न कृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः. Very good. One more time I will tell and you can tell one more time. That's it. Okay. नैव तस्य कृतेनार्थः न कृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः. नैव तस्य कृतेनार्थः न कृतेनेह कश्चन न चास्य सर्वभूतेषु कश्चिदर्थव्यपाश्रयः. Yes, very good, very good. Okay. Om Hari Om Tat Sat.